त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्य नन्तः सुरसरिदपि च श्रोतसां विश्वमूर्तेः ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानाम् उद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वम् नास्यन्तस्त्वद्विभूतेर्विगसतदिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानम् यदिह भवद्रुते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विगसति शनकैस्सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात्मकम् अखिल पदार्थेषु भिन्नेष्वभिन्नम् निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेष विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस् त्वयि हि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान्मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा आविष्टं मां तु दैवात् भवजलनिधिं पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्ते तीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्य स्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवातियत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वद्ध्याने पोकतुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपा चारुताभ्यां निर्विण्णः कर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामान् अयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षु नङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्धक्षय विमलमतिर्मुद्यमानो जनौघैः प्रागेवं प्राक विप्रो न खलु मम जनाः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदिह गुणगणम् भावयत् सर्वकारीति उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलप्रागूर्वशीं प्रत्यतिविवशमनास्
सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं शूद्रमेवेति गायन् तद्भक्तिं प्राप्य पूर्णसुखतरमचरत् तत्वदुद्धूय संगं भक्तोत्तम संक्रियामान पवनपुरपते अंतमे रुंधिरोगान्।